on to Dr. Sandeep Kumar Sharma, a great Nyaya scholar and Advaita Vedanta scholar. Just recently I had the great fortune and benefit of meeting him in Ujjain. We conducted a conference in Ujjain on pedagogy. There we conducted a Vachaspati. He is running Vedashastra Pathashalas, 3 Vedashastra Pathashalas, one in Ujjain, one in Omkareshwar and other parts of Madhya Pradesh. And he has many Shishyas there. I met him in Varanasi Vakyartha also. He is a very frequent participant in many Vakyartha a wonderful scholar, extraordinary scholar, and he is well known in those circles. There are many Shishyas, many disciples for him in different Shastras, and he was requesting INDICA to organize more Shastrarthas at Ujjaini, and I promised to him in behalf of INDICA that INDICA will definitely conduct many more Shastrarthas under his leadership. I will now give a brief introduction to Dr. Sandeep Kumar Sharma. He is a traditional scholar of Nyaya and Vedanta. Dr. Sandeep Kumar Sharma is a traditionally trained scholar in Nyaya and Vedanta Shastra. He has studied Nyaya Shastra and completed the Tenali exams in Nyaya Shastra under the tutelage of Mahamahopadhyaya Dr. Devadatta Govinda Patil. He completed his Vedanta Adhyayana under the tutelage of Dr. Kuppa Vishwanath Sharma in Tirupati. He has completed his PhD in Nyaya Shastra from National Sanskrit University, Tirupati. He has worked as a guest lecturer in Maharshi Panini Sanskrit University, Ujjain for a short period. Dr. Sandeep runs 3 Vedashastra Pathashalas in Madhya Pradesh. He is at present training around 6 students in Nyaya Shastra and around 100 plus students are studying Madhyandina Shakha of Shukla Yajurveda in the Pathashalas administered by him in Madhya Pradesh. Dr. Sandeep is bestowed with titles Shastra Pravara by Shringeri Mutt and Shastra Kalanidhi by the Governor of Madhya Pradesh. With this introduction, I request Dr. Sandeep Kumar Sharma to take forward. Guru Brahma, Guru Vishnu, Guru Devo Maheshwara, Guru Sakshat Parabrahma, Tasmai Shri Gurave Namah. Mama Shabda Shruyate? Shruyate. Samyak Shruyate. Samyak Shruyate. Adya Asyam Sadasi Vācaspati Mishranam विषये किंचित वक्तव्यम इति तेषां विषये कथनापेक्षया तैः यत् कार्यं कृतं तद्विषये अहं किंचित वक्तुम् इच्छामि। न्यायदर्शने वाचस्पति मिश्राणां महद् योगदानं यत् न्यायवार्तिकस्य उपरि तैः तात्पर्यटीका रचिता तत्र च अनुक्रमेण बहवो विषयाः तैः तत्र उल्लिखिता उद्धृताश्च सन्ति। अतः तत्र एकं प्रसिद्धं सार्वजनीनं विषयं तैः प्रतिपादितरीत्या अत्र किञ्चित् उपस्थापयितुम् इच्छामि। ख्यातिवादस्तावत् एकः प्रसिद्धः विषयः। सर्वेष्वपि दर्शनेषु अयं विषयः भिन्नभिन्नरीत्या प्रवर्तते। यथा न्यायशास्त्रे अन्यथा ख्यातिं मन्यन्ते नैयायिकाः, केचन अनिर्वचनीया ख्यातिं मन्यन्ते, केचन सदसत् ख्यातिं मन्यन्ते, केचन ख्यातिं नैव मन्यन्ते, केचन असत् ख्यातिं मन्यन्ते इति रीत्या अत्र प्रभेदाः बहवः सन्ति। नैयायिकास्तावत् अन्यथा ख्यातिं मन्यन्ते। तत्र वाचस्पति मिश्रैः दुःखजन्म प्रवृत्तिदोष मिथ्याज्ञानानाम् उत्तरोत्तरापाये तदनन्तरापायाद् अपवर्गः इति यत् न्यायसूत्रं तस्य सूत्रस्य विवरणार्थं
भाष्यं वार्तिकञ्च प्रवृत्तं। तत्र वार्तिकस्य विवरणावसरे मिश्रैः बहवः ख्यातिविषयाः अत्र उपन्यस्ताः सन्ति। तत्र प्रथमतः न्यायसिद्धान्ते कथं ख्यातिविषये आलोचना वर्तते इति मिश्राः वदन्ति। वार्तिके तावत् को नाम विपर्ययः, कः पुनरयं विपर्ययः इति प्रश्नः, तस्यैव उत्तरं वार्तिककारैः दत्तम्। अतस्मिंस्तत् इति प्रत्ययः। एवञ्च वार्तिककारस्य एतावदेव वाक्यम् अतस्मिंस्तत् इति प्रत्ययः, तं वाक्यम् आधारीकृत्य वाचस्पति मिश्रैः अत्र बहु प्रपञ्चितं वर्तते। इदानीम् एकम् उदाहरणेन एनं वयं वाक्यं चिन्तयामः। अतस्मिंस्तत् प्रत्ययः तदभावति तत्प्रकारकं ज्ञानम् इति फलितार्थः। तत्र शास्त्रीयम् उदाहरणं तावत् अनात्मनि शरीरे आत्मत्वप्रत्ययः जायते, तत्र तदभावति आत्मत्वाभावति शरीरे आत्मत्वप्रत्ययः अहम् इति गौरोहम् इत्यादि प्रत्ययो भवति। रजतत्वाभावति शुक्तौ रजतत्वप्रकारकप्रत्ययः जायते, इदं रजतम् इत्याकारकप्रत्ययः। एवञ्च अतस्मिन् तदभावति शुक्तौ तत् इति प्रत्ययः रजत इति प्रत्ययः जायते। तत्र अतस्मिन् तत् प्रत्ययः इति नैयायिकानां मध्ये तावत् अन्यथा ख्यातिः। कथमियम् अन्यथा ख्यातिः इत्युक्तौ शुक्तिस्तावत् न रजतत्ववती, पुरोवर्तिने दृश्यमाना शुक्तिः न रजतत्ववती, सा अन्यथा प्रतिपद्यते। अन्यथा नाम रजतत्वेन यः धर्मः शुक्तौ नास्ति रजतत्वरूपः, तेन धर्मेण तद्धर्मपुरस्कारेण सा शुक्तिः रजतम्, इदं रजतम् इति प्रतिपद्यते। अतः इयं बुद्धिस्तावत् अन्यथा ख्यातिर्भवति। अत्र अस्य भ्रमस्य ईषत् प्रक्रियां पृष्ठभूमिं वा पश्यामश्चेत् कथम् अयं भ्रमः जायते इति चेत्, यथा कश्चित् पुरुषः किञ्चित् द्रव्यं यत् चकासते तत् पश्यति, तत् दृष्ट्वा तत्र च चाकचक्यं दृष्ट्वा तस्य रजतस्य स्मरणं जायते। यतोहि चाकचक्यं तावत् शुक्तौ रजते च विद्यमानः सामान्यः धर्मः, अतः द्वयोः इदं सारूप्यं। यत्र भ्रमः भवति तत्र सारूप्यं विशेषश्च इदम् उभयम् अपेक्षते। यथा शुक्तेः रजतेन सह चाकचक्यरूपं सारूप्यं वर्तते, सादृश्यं वर्तते। अयं तावत् अनयोः सामान्यधर्मः। शुक्तेः परं रजतत्व अनाधारता वर्तते इति कृत्वा अयं विशेषधर्मः। तर्हि एताभ्यां सामान्यविशेषाभ्यां किं भवति, चाकचक्यज्ञानेन पूर्वं कदाचित् दृष्टं यद् रजतं तस्य अत्र स्मरणं जायते। तथा च इदं स्मरणं तावत् सन्निकर्षात्मकं, नैयायिकैः स्वीक्रियमाणं ज्ञानलक्षणाप्रत्यासत्यात्मकं। तेन ज्ञानलक्षणाप्रत्यासत्तिसन्निकर्षेण स्मरणात्मकेन इदं पदार्थे शुक्तौ प्रकारविधिया रजतत्वं भासते, तथा च ज्ञानस्य तावत् स्वरूपं भवति इदं रजतम्। नैयायिकानां मध्ये तावत् इदम् एकम् अखण्डं ज्ञानं भवति। यतोहि मिश्रैस्तावत् अग्रे
बहूनि मतानि दूषितानि सन्ति अन्यथा ख्याति समर्थनाय। तत्र अन्येषां दार्शनिकानां भिन्ना भिन्ना रीतिः। तत्र प्राभाकरास्तावत् ज्ञानद्वयं मन्यन्ते। तन्निषेधमुखेन इदानीं मया उच्यते। नैयायिकास्तावत् इदम् एकम् एव ज्ञानं मन्यन्ते, इदं रजतम्। एवञ्च तद् ज्ञानं रजतार्थिनं पुरुषं पुरोव्रतिनि पदार्थे प्रवर्तयति। तथा च रजतार्थी पुरुषः तत्र गत्वा नाम इदं रजतमिति ज्ञात्वा प्रवर्तते, तत्र गत्वा च रजतं न लभते, तदा तस्य बाधकप्रत्ययो भवति नेदं रजतम् इत्याकारकम्। एवञ्च पूर्वं ज्ञातं यत् इदं रजतमिति, ततः परं बाधकप्रत्ययो भवति नेदं रजतमिति। एतद् उभयमपि अन्यथा ख्यातिवादिनां नैयायिकानाम् उपपद्यते। इदम् अस्मिन् सन्दर्भे वाचस्पतिमिश्रैः असत्ख्यातिवादिनां, प्राभाकराणां, वेदान्तिनां सर्वेषां मतं दूषितं। सर्वत्र मिश्राः एवं तत्र पृच्छन्ति, नाम इदं रजतम् इत्याकारकं खलु ज्ञानं, तर्हि या काचित् ख्यातिर्भवतु, असत्ख्यातिर्भवतु, अन्या वा काचित् ख्यातिर्भवतु, अनुभवसिद्धं तावत् इदं रजतम् इत्याकारकं ज्ञानं, तर्हि इदं रजतम् इत्याकारकता परम् उपपादनीया, पुरोवर्तिनी प्रवृत्तिश्च उपपादनीया, पुनश्च बाधकप्रत्ययेन निषेधोऽपि अत्र उपपादनीयः। इदं सर्वत्र ते पृष्ट्वा दूषयन्ति। अतः नैयायिकमते इदं कथम् उपपद्यते इति मया इदानीम् उपपादितम्। अत्र मिश्राणां वाक्यम् एकम् अत्यन्तं रमणीयम् एतस्मिन् सन्दर्भे, तदहम् उल्लेखितुम् अत्र इच्छामि। ते वदन्ति, केचित्तु स्वाकारं बाह्यत्वविषयं ज्ञानं विपर्ययः इत्याचक्षते। इदं तावत् बौद्धानां मतम् इति मन्ये। अन्ये तु नाम बौद्धेष्वपि ये माध्यमिकाः बाह्यं विषयं न मन्यन्ते, तेषां मतम् अपि वाचस्पतिमिश्रैः आदौ उल्लिख्य दूषितं वर्तते। अन्ये तावत् असद्विषयं ज्ञानम्, असदेव पदार्थः तत्र ज्ञाने भासते, इदं रजतम् इत्याकारकज्ञाने असदेव पदार्थः तत्र भासते। अन्ये असद्विषयं ज्ञानम्, अन्ये तु अनिर्वचनीयज्ञानम्, अपरे तु अग्रहणमेव, अन्यथा ख्यातिः इति वृद्धाः। एवञ्च असद्विषयं ज्ञानम् इति इत्येव पूर्वपक्षे वर्तते, अन्ये तु अनिर्वचनीयं ज्ञानम् इत्येव पूर्वपक्षे वर्तते। इदमपि वेदान्तिनां मतं किञ्चित् एव तैः तत्र दूषितं वर्तते। अपरे तु अग्रहणमेव, अत्र अग्रहणमेव इत्यनेन तैः प्रभाकरमतम् अनूद्य तत्र दूषितं वर्तते। ततः परम् अन्यथा ख्यातिः इति वृद्धाः। अत्र वृद्धाः इत्यनेन अन्यथा ख्याति पक्षे वाचस्पतिमिश्राणां पक्षपातो दृश्यते। पूर्वं यानि मतानि केचित्तु अन्ये तु इत्यनेन उक्तानि, इदानीं तु अन्यथा ख्यातिः इति वृद्धाः इत्यनेन अत्र तेषां स्वारस्यं प्रतिभाति। अत्र उत्तरम् अतस्मिंस्तत्प्रत्ययः इति। एवञ्च अत्र क्रमेण मिश्रैः बहूनि मतानि अनूद्य दूषितानि। तत्र एकं मतं तैः उपस्थापितं, तदहं मिश्राणां रीतिम् अनुसृत्य किञ्चित् अत्र उपस्थापयितुम् इच्छामि। मिश्राः किं वदन्ति, यत् असत् विषयकम् इदं ज्ञानम्, इदं रजतम् इत्याकारकं यद् ज्ञानं तत् असद्विषयकम्। कथम् असद्विषयकम् इत्युक्तौ, इदं रजतम् इति ज्ञात्वा पुरुषः यदा प्रवर्तते, प्रवृत्य च रजतं न लभते, तदा नेदं रजतम् इत्याकारकं ज्ञानं तस्य जायते। एवञ्च अयं बाधकप्रत्ययः एव पूर्वविज्ञानस्य असद्विषयकत्वं बोधयति। यतोहि कथं तस्य उल्लेखः नेदं रजतम्, एवञ्च नया असद्विषयकत्वं तस्य पूर्वविज्ञानस्य प्रतिपाद्यते। अतः इदं रजतं पूर्वविज्ञानम् इत्युक्तौ इदं रजतम् इत्याकारकं प्रवर्तकं विज्ञानम्।
एवं च इदं रजतम् इत्याकारकं तद् ज्ञानं तद् असद्विषयकम्। असद्विषयकं नाम असदेव रजतं तत्र विषयः इति तत्र आयाति। तत्र इदानीं चिन्ता भवति, भोः असद्विषयकम् इदं ज्ञानं कथं सम्भवति? यतोहि यः पदार्थः असत् सः विषयः कथं भवेत् ज्ञानस्य? विषयता या भवति, ज्ञानविषयता या भवति, सा विषयता तावत् सति पदार्थे भवति, न तु असत् पदार्थे। यथा शशशृङ्गम् अलीकम् असत्, तत्र ज्ञानविषयता नास्ति। तद्वत् इदं रजतम् इत्याकारकं ज्ञानं तत्र असत् यदि रजतं तर्हि तत्र ज्ञानविषयता कथं स्यात्? तदा समाधानम् उच्यते, न हि विषयत्वं नाम कारणत्वं येन असति न स्यात्। विषयत्वं नाम न कारणत्वं। यतोहि कारणत्वम् इति व्यतिरेकदृष्टान्तः। कारणत्वं तावत् यः सत्पदार्थो भवति तस्यैव कारणत्वं। यश्च सन् सेव किञ्चित् कार्यकारी भवति। यथा सद् भवति रजतं, वस्तु सद् यद् रजतं तद् रजतम् आदायैव अलङ्कारादि निर्माणं कर्तुं शक्यते। तद्वत् असता पदार्थेन किञ्चित् कार्यं कर्तुं न शक्यते। तद्वत् प्रकृते विषयत्वम् इति कारणत्वं स्यात् तर्हि सति एव स्यात्। विषयत्वं तु न कारणत्वम्। अतः तया विषयतया सति एव भाव्यमिति न नियमः। अतः इदं विषयत्वं तावत् असत्पदार्थेऽपि भवितुमर्हति। तस्मात् असदपि रजतम् अस्मिन् ज्ञाने विषयो भवति इति आयातम्। तर्हि कथम् इदं ज्ञानम् असत्पदार्थं कथं विषयीकरोति? तदा उच्यते, अयं तावत् स्वकारणाधीनः सामर्थ्यातिशयः। ज्ञानस्य तावत् इदं सामर्थ्यं स्वकारणैः एव अत्र ज्ञाने तादृशं सामर्थ्यम् आधीयते यत् ज्ञानं यथा सन्तं पदार्थं सन्तं रजतादिकं यथा विषयीकरोति एवमेव ज्ञानम् असन्तमपि रजतादिकं विषयीकरोति। एवञ्च ज्ञानस्य इदं सामर्थ्यं, ज्ञानसामर्थ्यादेव असत्पदार्थोऽपि तत्र भासते इति। एवञ्च असत्पदार्थः अत्र भासते, पुनश्च ज्ञानस्य तत् सामर्थ्यं स्वकारणाधीनम् इत्यपि उक्तम्। इदञ्च ज्ञाने विद्यमानं मिथ्यात्वमपि इदमेव यत् असत्प्रकाशनसामर्थ्यं। यत् तत्त्वज्ञानं वस्तुतः रजतविषयकं यत् इदं रजतमित्याकारकं ज्ञानं, सद्रजतविषयकं ज्ञानं, तस्य ज्ञानस्य तावत् सत्प्रकाशनसामर्थ्यं भवति। तत् सत्प्रकाशनसामर्थ्यमेव तस्य ज्ञानस्य याथार्थ्यम् अथवा तत्त्वज्ञानत्वम्। मिथ्याज्ञानानां तावत् असत्प्रकाशनसामर्थ्यमेव मिथ्याज्ञानत्वम्। इदमेव तेषां ज्ञानानाम् अविद्यात्वम्। एवञ्च तस्मात् असदेव रजतादिकं भासते इति केषाञ्चित् मतं पूर्वपक्षरीत्या संक्षेपेण मिश्रैः अत्र प्रतिपादितं। तस्य दूषणमपि मिश्राः अत्यन्तं रमणीयतया कुर्वन्ति। तेषां या पदार्थस्य प्रतिपादनस्य, पूर्वपक्षप्रतिपादनस्य एवं खण्डनस्य या रीतिर्वर्तते सा अस्माभिः प्रतिपादनीया इत्यपेक्षया तत्र प्रतिपादने तावत् स्वारस्यं नायाति। यस्तु तेषां ग्रन्थं स्वयं पठति तदा एव तेन पुरुषेणैव तत्र तेषां स्वारस्यं, तत्र या रसोत्पत्तिः तेनैव अनुभोक्तुं शक्यते। उभयतः मिश्राणाम् एवं दृश्यते, पूर्वपक्षमपि तथा प्रतिपादयन्ति, एवं
तत् खण्डनमपि तेनैव किम् आग्रहेण कुर्वन्ति। एवञ्च अत्र तेषैः खण्डनम् आरभ्यते। इदम् असद्विषयकं ज्ञानं भवता उच्यते। तर्हि कथम् असद्विषयकम्? अत्र एकः विकल्पः वर्तते। किम् इदं ज्ञानम् असत्पदार्थं सदात्मना गृह्णाति, अतः इदं ज्ञानम् असद्विषयकं ज्ञानं भवता उच्यते। यथा असत् रजतं सदात्मना गृह्णाति, नाम इदं रजतमित्याकारकं ज्ञानं तत् वस्तुगत्या भासमानं रजतं तत् असदेव, किन्तु सत्त्वेन गृह्णाति। अतः असदेव रजतं सदात्मना गृह्णाति इति कृत्वा इदं ज्ञानम् असद्विषयकम् इति ज्ञानम् उच्यते वा? अथवा सदैव पदार्थं सन्तमेव पदार्थं सदन्तरात्मना गृह्णाति, नाम सत्पदार्थः, इदानीम् उदाहरणार्थं सत्पदार्थः शुक्तिः, सा च पुरस्ताद् वर्तते, तां सतीं शुक्तिमेव सदन्तरात्मना, सदन्तरम् अत्र रजतम्, एकं सत् एका सती शुक्तिः, सदन्तरं तावत् रजत, एवञ्च सदैव पदार्थं सदन्तरात्मना रजतात्मना गृह्णाति इति कृत्वा इदं ज्ञानम् असद्विषयकम्। असद्विषयकञ्च पुनः कुतः अस्य ज्ञानस्य इत्युक्तौ शुक्तिस्तावत् रजतात्मिका न भवति, एकं सत् सदन्तरात्मकं न भवति इति कृत्वा इदं ज्ञानम् असद्विषयकम्। एवञ्च अत्र द्वौ पक्षौ प्राप्तौ। प्रथमः पक्षः पुनः मया स्मार्यते, किम् असदेव सदात्मना गृह्णाति इति असद्विषयकम् इत्युच्यते, अथवा सदैव सदन्तरात्मना गृह्णाति इति कृत्वा असद्विषयकम् उच्यते। अत्र द्वौ विकल्पौ वर्तेते। तत्र तावत् प्रथमः पक्षः न युक्तः इति अत्र दृश्यते। कथं न युक्तः इत्युक्तौ असद् सदात्मना गृह्णाति, तर्हि ज्ञानस्याकारः कः? इदं रजतं। तर्हि इदं ज्ञानम् असद् सदात्मना नाम रजतात्मना गृह्णाति, तर्हि शुक्तिं तु न गृह्णाति। असत् सदात्मना गृह्णाति तर्हि सतीं शुक्तिकां न गृह्णाति इति अर्थात् लभ्यते। यदि सतीं शुक्तिकां न गृह्णाति इति इष्टापत्तिः इति उच्यते, तर्हि क्लेशः। यतोहि असत् सदात्मना गृह्णाति, सतीं शुक्तिकां न गृह्णाति। अत्र इदं ज्ञातव्यं यत् इदं रजतम् इत्यत्र द्वौ अंशौ वर्तेते। इदं तेन उल्लिख्यमाणः पदार्थः पुरोवर्ति पदार्थः। रजतम् इत्युक्तौ तत्र भासमानः कश्चित् पदार्थः, तत्र विषये विवादः वर्तते। किन्तु पुरोवर्ति पदार्थं तु अस्मिन् ज्ञाने भासते इति प्रायः सर्वेषां सम्मतिर्वर्तते। इदानीम् एतेषां मते, असत्ख्यातिवादिनां मते, यदि असत् सदात्मना गृह्णाति इति चिन्तयामः, तर्हि तत्र पुरस्तात् सन्तं पदार्थं न गृह्णाति इति आगतं। तर्हि सतीं शुक्तिकां न गृह्णाति इति प्राप्तं। तर्हि सतीं पुरोवर्तिनीं शुक्तिकां यदि न गृह्णाति, तर्हि अयं रजतार्थी पुरोवर्तिनी कुतः प्रवर्तते? यदि पुरस्तात् विद्यमानं पदार्थम् इदं ज्ञानं न विषयीकरोति, तर्हि अयं रजतार्थी पुरोवर्तिनी कुतः प्रवर्तते? अन्यत्र कुतो न प्रवर्तते? रजताभावे कुतो न प्रवर्तते? यस्मात् पुरस्तात् प्रवर्तते तस्मात् पुरोवर्तिनं ज्ञानं पुरोवर्तिनम् इदं ज्ञानं गृह्णाति। पुरोवर्तिनं नाम शुक्तिकां गृह्णाति। अन्योऽपि एकः विषयः इति उच्यते मिश्रैः। सः पुरुषः प्रवर्तते,
प्रवृत्य च रजतं न लभते तदा तस्य बाधज्ञानं जायते। सः तत्र गत्वा अङ्गुल्या निषेधं करोति। अङ्गुलीं निर्दिश्य तत्र निषेधं करोति, नेदं रजतम्। यदि तेन पुरुषेण तत्र रजतत्वं न, तत्रैव पूर्ववर्तिनि पदार्थे एव रजतत्वं न गृहीतं स्यात् तर्हि नेदं रजतम् इति तेन कथम् उक्तं स्यात्? यत्र रजतत्वं गृहीतं तत्रैव खलु निषेधः भवेत्। यस्मात् पूर्ववर्तिनं द्रव्यम् अङ्गुल्या निर्दिश्य नेदं रजतम् इति निषेधं करोति, तस्मात् तत्र तेन पूर्वं रजतत्वं गृहीतम्। एवञ्च किम् आगतम् एतावता असत्ख्यातिवादिना यत् पूर्वमुक्तम् असत् सदन्तरात्मना गृह्णाति, तस्य पक्षस्य इदानीं अनाधारता प्राप्ता। यतोहि असत् यदि गृह्णीयात् तर्हि पूर्ववर्तिनः अङ्गुल्या निर्देशः तत्र च रजतत्वस्य निषेधः न स्यात्। तस्मात् सत्पदार्थः एव इदन्त्वेन तत्र अभात्। एवञ्च तस्मिन् पदार्थे रजतत्वस्य भानम्। इदानीं तर्हि एकः पक्षस्तु गतः, असत् असत् सदात्मना गृह्णाति इति कृत्वा इदं ज्ञानम् असद्विषयकम् इति न स्वीकर्तुं शक्यते। तर्हि किम् इत्युक्तौ द्वितीयः पक्षः आश्रयितव्यः। तत्तावत् सदैव सदन्तरात्मना गृह्णाति। तर्हि सत् शुक्तिः तां शुक्तिं सदन्तरात्मना रजतात्मना गृह्णाति। एवञ्च सा च शुक्तिः रजतात्मिका न भवति इति कृत्वा इदं ज्ञानम् असद्विषयकं भवति। असत् इदानीं कथं भवति इत्युक्तौ असत् इत्युक्तौ न सत् न सत् असत् इति सत्त्वनिषेधः अत्र न भवेत्। यथा शुक्तिः न सत् नाम न रजतं, रजतञ्च न सत् न शुक्त्यात्मकं, सदन्तरं भवति रजतम्। एका सती शुक्तिः सदन्तरञ्च रजतम्। अतः असदित्युक्तौ अत्र सत्त्वस्य निषेधो न, अपि तु सद्भिन्नत्वं। किञ्चित् सद्भिन्नत्वं रजते वर्तते, अतः सदन्तरं रजतं तदात्मकतया शुक्तिकां गृह्णाति इति कृत्वा इदं ज्ञानम् असद्विषयकं भवति। अत्र असत्पदस्य व्युत्पत्त्यन्तरं स्वीकृत्य द्वितीयः पक्षः उन्नीयः। एवञ्च एवं यदि चिन्तयामः तर्हि पूर्ववर्तिनीं शुक्तिकामेव सदन्तरात्मना रजतात्मना गृह्णाति इति, तर्हि अत्र अस्माकं तु अनुमतिर्वर्तते। मिश्रा वदन्ति तत्र अनुज्ञया वर्तामहे। शुक्तिरेव रजतात्मना असति इति तदाकारतया ताम् आलम्बमानं मिथ्याज्ञानम् असदालम्बनम् उच्यते, तत्र अनुज्ञया वर्तामहे। अस्मिन् पक्षे तु अस्माकं यदि एतादृशं तव एतादृशः तव यदि असत्ख्यातिवादः, तर्हि इयम् असत्ख्यातिस्तावत् अस्माकम् अन्यथाख्यातितुल्यैव वर्तते। अतः तत्र अनुज्ञया वर्तामहे। यतोहि सिद्धान्तेऽपि पुरोवर्ती किञ्चित् द्रव्यं तत् शुक्त्यात्मकं स्वीकरोतु, तर्हि तद्द्रव्यं तस्य द्रव्यस्य अत्र रजते भानं तादात्म्यभानं भवति इति कृत्वा इदं रजतम् इत्याकारकज्ञानं तत्र जायते। अतः एतादृशज्ञानं तावत् मिथ्याख्यातिरेव। अतः एतावत् युक्त्या असत्ख्यातिवादः मिश्रैः दूषितः। तत्रैव किञ्चित् संक्षेपेण एतेषां प्रायः इदं वेदान्तिनां मतम् अनिर्वचनीयख्यातिवादोऽपि एतैः तत्र दूषितः वर्तते। अत्र बहुतैः विवरणं तु न कृतं, किन्तु इदं तावत् तेषां प्रसिद्धम्। इदं रजतम् इत्याकारकज्ञानं यद् वर्तते तस्मिन् ज्ञाने
यत् रजतं भासते तद् यदि सत् स्यात् तर्हि उत्तरज्ञानेन न बाध्येत। यदि भासमानं रजतं सत् स्यात् तर्हि उत्तरज्ञानेन न बाध्येत। यदि सच्चेत् न बाध्येत, असच्चेत् न निवर्तेत इति तेषां किञ्चिदस्ति। अतः अयं सदसत् न सत् नापि असत् अनिर्वचनीयं तत्र रजतं भासते। अनिर्वचनीयं किञ्चित् रजतं तत्र उत्पद्यते अज्ञानात् मायया तस्य पुरुषस्य अविद्यया वा तत्र उत्पद्यते इति ते मन्यन्ते। तेषां काचित् प्रक्रिया अन्या। अत्र तावत् मिश्रैः तत्सर्वं नोक्तं। तावत् किञ्चित् संक्षेपेणैव तेषां दूषणं कृतं। किं यः पुनः अद्वैतवादिनां प्रपञ्चः वैनाशिकानां वा सामान्यादिः न बहिः किन्तु अलीकं तद्विषयञ्च ज्ञानं मिथ्याज्ञानम् इत्यपि न सम्भवति इति। यतोहि मया प्रारम्भे उक्तमासीत् यत् मिश्राः किं मन्यन्ते, यत्र मिथ्याज्ञानं जायते तत्र पुरोवर्तिनः पदार्थस्य तदुपरि प्रकारविधिया भासमानस्य च पदार्थस्य सारूप्यं किञ्चित् अपेक्षते। सारूप्यस्य ज्ञानं विशेषस्य ज्ञानं च यदि भवति तदा एव तत्र भ्रमात्मकं ज्ञानं सम्भवति, अन्यथा तु न सम्भवति। तर्हि ये तु अनिर्वचनीयम् अलीकं पदार्थम् इति वदन्ति तद् अत्र न सम्भवति। यतोहि यस्तु अलीकः पदार्थः भासते तादृशस्थले अलीकपदार्थस्य वसत्वात् सारूप्यं न सम्भवति। सारूप्यं तावत् विषयनिष्ठं विषयेव न भवति इति कृत्वा तद्धर्मिकं सारूप्यमपि अप्रसिद्धं। सारूप्यं न भवति इति कृत्वा भ्रान्तिर्न भवति। तावत् सारूप्यज्ञानं भ्रान्तिं प्रति कारणं, कारणाभावात् कार्योत्पत्तिर्न जायते इति। अतः अलीकमेव तत्र भासते इति वक्तुं न शक्यते। अन्यच्च अनिर्वचनीयता यत्तैः उच्यते तदंशेऽपि मिश्रा वदन्ति अनिर्वचनीयतापि अत्र विषयस्य न सम्भवति। यतोहि यदा तु इदं रजतमित्याकारकं ज्ञानं तदा भासमानपदार्थः सत्त्वेन उल्लिखितो भवति। यदा मिथ्याज्ञानं तदा तस्य सत्त्वेन निर्वचनं। यदा तु सा प्रवर्तते गत्वा च नेदं रजतम् इति तस्य बाधप्रत्ययो जायते तदा बाधकप्रत्ययसमये तस्य असत्त्वेन निर्वचनं नेदं रजतमिति। अतः तस्य द्रव्यस्य अनिर्वचनीयता तावत् न सम्भवति। अतः अयम् अनिर्वचनीयख्यातिवादोऽपि न योग्यः इति मिश्राणाम् आशयः। इतः परं मिश्रैः प्रभाकरमतस्य किञ्चित् उल्लेखं कृत्वा पूर्वपक्षं समुपस्थाप्य तस्यापि दूषणं कृतं वर्तते। मम समयः कियान् अस्ति एकवारम् उच्यते चेत् अहम् अग्रे वदामि, अन्यथा अत्र उपसंहरामि। प्रभाकरमतम् अत्र किञ्चित् बृहदस्ति। उपसंहरन्ति चेत् वरं समयः अत्र नास्ति। अन्यः भाषणमपि करणीयमपि। आम् आम् आम्। तर्हि इत्थं मिश्रैः बौद्धानां मतं, असत्ख्यातिवादिनां मतं, वेदान्तिनाम् अनिर्वचनीयख्यातिवादिनां मतं, प्रभाकरस्य मतं, एतानि मतानि सर्वाण्यपि क्रमशः दूषयित्वा अत्यन्तं स्वरसतः युक्त्या च दूषयित्वा अन्ततः अन्यथाख्याति अत्र व्यवस्थापिता वर्तते। अत्र इदम् आलक्ष्यते कथम् एकस्यैव पुरुषस्य नानादर्शनेषु स्वातन्त्र्येण सञ्चरतः
कथम एतावतां युक्तीनां तत्र स्वारस्येन उपवादनं संभवति, एतादृशं सामर्थ्यं कथं संभवति, इदं सामर्थ्यमेव तेषां अलौकिकतां द्योतयति। अस्माकं महत्पुण्यं यत् एतेषां मिश्राणां ग्रन्थानां पठनस्य पाठनस्य च अवसरः तदा तदा लभ्यते। अद्य इंडिका एकेडमी द्वारा अपि अयम् एकः सम्यक् अवसरः प्रतिपादितः यत् एतेषां ग्रन्थदर्शनम् एतन्निमित्तेन जातम्। अतः मया सह एते सर्वेपि अत्यन्तं पुण्यभागिनः भवन्ति। अतः सर्वानपि धन्यवादान् वितीर्य मम वाणीम् अत्र विरमामि। धन्यवादाः आचार्यः। I will try to give a brief summary of what Dr. Sandeep Kumar Sharma ji was giving. This is actually, he was focusing on a very minute and specific topic covered by Vachaspati Mishra Mahodaya. Throughout, he was using the plural, Mishraha, in respect as an honorific for Vachaspati Mishra. This was about the reference to discussion of Khyātivāda by Vachaspati Mishra. He introduced all the Khyātivādas that are actually available. There are multiple kinds of Khyātivādas. Actually, we need to know those Khyātivādas. Atma Khyātivāda, Asat Khyātivāda, Akhyātivāda, Anya Adha Khyātivāda, and Anirvachaniya Khyātivāda and Sat Khyātivāda. All these, and he was focusing on how Vachaspati Mishra deals with the question of Asat Khyāti. So let me just tell you, this is all about cognition and apprehension. So, while cognizing an object, if the cognizing individual apprehends that object is there, that apprehension is called Khyāti. And how the process happens, how the cognition, how the apprehension happens, and if there is an error in cognition, what is the source of that error in cognition is discussed in the various Khyātivādas in various schools of philosophy. And he spent a lot of time, Dr. Sandeep Kumar Sharma spent a lot of time discussing how the Asat Khyātivāda, that is the non-existential apprehension, that is apprehension of non-existence, happens as per the Bauddhas. This, he was saying, this is explained by Vachaspati Mishra to explain to us what is the Purva Paksha, what is the Bauddha Paksha. He goes in detail. And for this, the example of a seashell being taken as silver. This is a standard example taken for all such discussion. So why and how a seashell is taken as silver is being discussed here. And Vachaspati Mishra, before finding fault with or exposing the fault of the Purva Paksha, Bauddhas, explains what actually they mean. This is the standard method in all the logical tradition, Anuvada. So say what the Purva Paksha does in a very sincere way, in a very exact way, in a way acceptable to the Purva Paksha. He explains the Asat-Khyāti as per the Bauddhas. And there the crucial problem is when the seashell is being taken as silver, is there a cognition of non-existence of silver? Or is there a realization of error in taking the seashell as silver? So the Asat-Khyātivāda is saying that after realizing that the seashell is not silver, the cognition, the individual who is getting the cognition of silver there
is getting a cognition of non-existence of silver there. So that cognition of non-existence of silver is asat khyati. There is this apprehension of non-existence. So he brings out, he does the anuvada of the Purva Paksha and then goes on to show the defect in that argument, and to show the defect in that argument, to show the weakness of the argument, he says, Vachaspati Mishra argues that the how this process is taking place, seashell, the person who is going towards the seashell, taking it as silver, is actually at that time having a cognition of silverness of the seashell only. But after going there, he is realizing that the silverness of seashell is not correct. So the problem there is not that there is a non-existence of silver there. The problem there is the error in cognizing the seashell as the silver. So what is happening there is the realization of the error in the cognition of seashell as the silver. It is not the cognition of non-existence of silver. So the Purva Paksha is wrong in saying that there is a cognition of non-existence. The Purva Paksha has to realize that it is the cognition of silverness in seashell is realized to be wrong. It is that realization that is happening. So because of that realization, what is happening is not the non-existence, the cognition of non-existence of silver. It is the breaking, it is the collapse of the cognition of silverness of seashell. So he goes on later to show that there are other arguments also. There is another Khyātivāda called Anirvachaniya Khyātivāda, which is actually taken by Vedantins. And they show that at the same time there is Satkhyati and Asatkyati of the same entity. And he goes on to show the weaknesses in the Anirvachaniya Khyātivāda of Vedantins also. As per the Nayayika Vada, because he is at present he is a Nayayika. He is actually arguing as a Nayayika, though he in Bhāmatī and other places he is a Vedantin. So there he will take a Vedantin position and he will argue for Anirvachaniya Khyati also. But at this point in Tika, he is taking the position of Nayayika, and he is showing that the weakness in the Asatkhyātivāda of the Buddhas is that it is actually in an indirect way they are talking about Akhyatyo. In the way thinking that they are arguing for Asatkyati, they are arguing for Akhyati only. So he shows such weaknesses, and very interestingly, very enjoyably, Dr. Sandeep Kumar Sharma was saying, if you actually read the way the sentences are constructed by Vachaspati Mishra, then you will get the rasa, the way swarasya of his argument, the beauty in that argument you will get. But I am trying to represent Vachaspati Mishra as well as possible. But only if you read the original book only, you will be able to get the actual swarasya, actual rasa in the way he brings out all these details. He was saying, and he was about to talk about more aspects from Vachaspati Mishra. Because of paucity of time, he was not able to cover the remaining aspects.